व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य तत्रापि द्वितीयाह्निकस्य व्याख्यानं चलति। साम्प्रतम् अत्र सूत्रं वर्तते पुंयोगादाख्यायां यस्य व्याख्यानं प्रचलन् वर्तते। अत्र वयं विचारं कुर्मः यत् अत्र या एषा परिभाषा अत्र समाश्रिता कृतग्रहणे गतिकारक पूर्वस्यापि ग्रहणं तद्विषये अत्र विचारः चलति। भाष्यकारेण कृतग्रहणे गतिकारक पूर्वस्यापि ग्रहणं भवति इति संघातात् उत्पत्तिर् भविष्यति। अर्थात् कृत प्रत्ययान्तस्य ग्रहणे गति विशिष्टस्यापि कृत प्रत्ययान्तस्य कारक विशिष्टस्यापि कृत प्रत्ययान्तस्य ग्रहणं भवति। अतः प्रातिपदिक संज्ञा यः समुदायः समस्त समुदायः कृदन्तः वर्तते तस्मात् प्रातिपदिक संज्ञा भविष्यति इति अनया रीत्या अत्र कथयति। अनया परिभाषया प्रत्ययग्रहण परिभाषा बाध्यते। अर्थात प्रत्ययग्रहणे तदादे तदन्तस्य ग्रहणं या परिभाषा वर्तते तस्य बाधा भवति। अत्र यदि तर्हि एषा परिभाषा नैतदस्याः परिभाषायाः प्रयोजनम्। अर्थात या परिभाषा अत्र समाश्रिता वर्तते तत्र प्रत्ययग्रहणे तदादेः तदन्तस्य ग्रहणम् इति यदा एषा परिभाषा वर्तते तदा गतिकारको पदानां कृद्भिः सह समासवचनं प्राक् समुत्पत्तेः गतिकार कृतग्रहणे गतिकारक पूर्वस्यापि ग्रहणम् इति परिभाषायाः अत्र प्रयोजनं तत्र न भवति। यतोहि तत्र अतः किं स्यात् तत्र सांकूटिनम् इत्यादेः सिद्धिः न भवितुमर्हति। अतः अकृते एव समासे कृतग्रहण परिभाषया संघातात् तद्धितोत्पत्तिर् भविष्यति इति तात्पर्यम् एतस्य कैयटः आह। एतस्मिन् विषये भाष्यकारः पुनः विचारेण कथयति। भवान् कथयति अत्र अकृते एव समासे कृतग्रहण परिभाषा संघातात् तद्धितोत्पत्तिर् भविष्यति तदुचितं नास्ति। तत्र न सिद्ध्यति। किं कारणं? तस्य प्रातिपदिक संज्ञा एव नास्ति। प्रातिपदिकात् तद्धितोत्पत्तिर्भवति। ज्ञा प्रातिपदिकात् इत्यस्य अधिकारः वर्तते। अधिकारस्य सत्त्वात् अत्र यदा प्रातिपदिक संज्ञा एव नास्ति तर्हि कथं तद्धितोत्पत्तिः तत्र स्यात्? तस्य प्रातिपदिक संज्ञाभावात्। चेदुच्यते कृदन्तत्वात् तस्य प्रातिपदिक संज्ञा भविष्यति। यतोहि कृतग्रहणे गतिकारक पूर्वस्यापि ग्रहणम् इति रीत्या अत्र गतिपूर्वस्यापि सांकूटिनम् इत्यस्य ग्रहणम् अत्र भविष्यति। अतः अत्र प्रातिपदिक संज्ञा भविष्यति। तदा उच्यते न च इदानीं प्रातिपदिक संज्ञामपि एतया परिभाषया इह शक्यम् उपस्थातुम्। अर्थात् प्रातिपदिक संज्ञा विषये अपि एतया परिभाषया इह उपस्थातुं शक्यम्। अर्थात् अत्र प्रातिपदिक संज्ञा भवितुमर्हेत्। अनया परिभाषया रीत्या उच्यते नेत्या। कथं? यदा एवम् उच्यते यत् प्रातिपदिक संज्ञा तस्य सत्त्व वर्तते इति कृत्वा तत्र अत्र अनया परिभाषया
अत्र सुबुत्पत्ति तत्र प्रत्यय विधानं भवितुमर्हेत् तदा उच्यते यदा इत्थं ब्रूते तर्हि मूलकेन उपदंशम् इत्यत्र कारकपूर्वकं मूलकेन उपदंशम् मूलकेन उपदंशम् इति वर्तते। अत्र वाक्येऽपि तत्र प्रातिपदिक संज्ञा स्यात्। वाक्यस्य प्रातिपदिक संज्ञायां जातायां सुबो धातु प्रातिपदिकयोः इत्रेण लुक् प्रसज्येत। अपि च स्वरे अपि दोषः स्यात्। यथा प्रकारकः प्रकरणम्, प्रकारकः प्रकरणम् इत्यत्र किं भवति? प्रकारकः प्रकरणम् इत्यत्र स्वरविधानं यद्भवति तद्भवति तावत् यत् सूत्रमस्ति तस्य गतिकारको पदात् कृत् इति यत् सूत्रं वर्तते, तो अनेन अत्र गतिकारको पदात् कृत् इति सूत्रेण अत्र स्वर विधानं भवति। अर्थात् गतिकारको पदात् अत्र कृदन्तं प्रकृति स्वरं भवति तत्पुरुष समासे। तत्र सिद्धान्त कौमुद्याम् उदाहरणम् अपि प्रकारकः प्रहरणम् इति दत्तं वर्तते। तया रीत्या अत्र एतस्य गतिकारको पदात् कृदन्तम् उत्तरपदं प्रकृतिस्वरं भवेति। किन्तु यदा अत्र एवं उच्यते यत् समुदायस्य अनया परिभाषा तत्र ग्रहणं भवति तर्हि गतिकारकोपदत्वाभावात् अत्र एतेन सूत्रेण अत्र स्वरविधानं न स्यात्। अतः स्वरे च दोषात् गतिकारकोपदात् कृदन्तम् उत्तरपदं प्रकृतिस्वरं भवति। एष स्वरः न स्यात् समासाभावात्। अतः पूर्वं समासः अनन्तरं स्वरविधानं भवति। उच्यते अत्र दोषः नास्ति। भवतः कथनमस्ति अत्र प्रातिपदिकत्वं नास्ति, किन्तु अत्र प्रातिपदिक संज्ञे द्वे भवतः। अवयस्य या प्रातिपदिक संज्ञा भवति सा प्रातिपदिक संज्ञा कृत ग्रहणे गतिकारक पूर्वस्यापि ग्रहणे इति परिभाषया अवयवस्य प्रातिपदिक संज्ञा भवति। यदा समासः जायते तदा समासत्वात् प्रातिपदिक संज्ञा भवति। तो अत्र अवयवस्य या प्रातिपदिक संज्ञा वर्तते तया रीत्या तदाश्रय अत्र गतिकारको पदात् कृति सूत्रेण अत्र स्वरः भविष्यति, न कश्चन दोषः इति कथनस्य आशयः। अत्र का यः प्रदीपकारः सः कथयति यत् तत्र भाष्यं वर्तते अप्रातिपदिकत्वात् अत्र एतस्याः परिभाषायाः प्रवृत्तिर्न भविष्यति यदुक्तम् तस्य विषये ण च स्त्रियाम् अणिनूढः इत्यत्र प्रातिपदिकाधिकारात् णजन्तात् इणुनन्ताच्च प्रातिपदिकात् तद्धितः विधीयते। तत्र प्रकृतग्रहण परिभाषया णजन्त णजिनुणन्तत्वं सिद्ध्यति। प्रकृतग्रहण परिभाषा अत्र णजन्तत्वं सिद्ध्यति, इणुनन्तत्वं सिद्ध्यति, किन्तु प्रातिपदिकत्वं न भवति इति मत्वात्र प्रातिपदिक संज्ञा। यतोहि तत्र समास ग्रहणेन समासत्वात् प्रातिपदिक संज्ञा भवति इति धिया अत्र अप्रातिपदिकत्वात् न सिद्ध्यति इति कथनं वर्तते। तस्य समाधानं तत्र कृत्वात् प्रातिपदिक संज्ञा भविष्यति इति। अग्रे यत् विचारः अत्र सञ्जातः ननु चेदानीं प्रातिपदिक संज्ञामपि एतया परिभाषा यः शक्यम् उपस्थातुम् इति विषये कैयटः कथयति। कृत्तद्धित समासासित्यापि कृतग्रहण परिभाषया संकूटिन इत्यस्य विनापि प्राक्सुत्पत्तेः समासेन प्रातिपदिक संज्ञा भविष्यति। संकूटिन इत्यत्र तन्निबन्धनस्य तद्धित प्रत्ययः अत्र स्यात्, तेन सांकूटिनम् इति रूपं सिद्ध्येत्। किन्तु मूलकेन उपदंशस्तृतीयायाम् इति सूत्रेण अत्र पूर्वकदंश धातोः णमूल प्रत्ययकृते उपदंशम् इति भवति। तत्र यदि सगतिकारकस्य कृदन्तस्य प्रातिपदिक संज्ञा स्यात् तदा प्रातिपदिकान्तरवर्तित्वा लुग् अत्र प्रसज्येत, तेन मूलकेनोपदंशम् इति स्वरूपं तस्य न स्यात्। यद्येवं तृतीया प्रत्ययनस्राम् इति विकल्पेन समास विधानस्य किं प्रयोजनम् इति उच्यते तर्हि तत्र दधि उपदंशं भुक्ते इत्यत्र पक्षे प्रकृति भावः स्यात्। अर्थात् अत्र गतिकारको पदात् प्रकृति स्वरस्य उत्पत्ति स्यात्। अन्यथा असत्यस्मिन् विकल्प विधाने अमैवाभ्य इति सूत्रेण अत्र नित्य समासः भवति।
ततश्च सित नित्य समासयो शाकल प्रतिषेधः अत्र वक्तव्य इत्यनेन अत्र प्रकृति भावः प्रतिषिध्येत। एवं कैयटः एतस्मिन् विषये स्वीयं विचारम् अत्र दत्तवान्। अग्रे तत्र प्रकारकः प्रहरणम् इत्यत्र स्वरः न सिद्ध्येत गतिकारको पदात् कृत इति सूत्रे तस्मिन् विषये कैयटः कथयति अत्र समुदाय से प्रातिपदिक संज्ञां सत्यां सुबुत्पुत्तौ पद व्यपदेशः अस्ति न तु उत्तर पद व्यपदेशः। प्रातिपदिक संज्ञायां सत्यां सुबुत्पत्तौ पद व्यपदेशस्तु भवति किन्तु उत्तर व्यपदेशः न भवति। तत्र समुदाय से कृदन्त व्यपदेशे तदन्तर्भावात् गतेः तस्मात् कृदन्तम् उत्तरपदं न भवति इति कारक शब्दस्य प्रकृति सर्वत्र न स्यात्। वचनं किमर्थमिति चेत् उपपदार्थं स्यात् अभावस्य इत्यादौ। एवं गतिकारक ग्रहणं तु उत्तरार्थं स्यात् अथवा वचनस्य अप्रातिपदिकत्वात् लक्षणम् अप्रामाण्यं स्यात् एवं रूपेण कैयटः एतस्य व्याख्यानं कृतवान्। अग्रे यत् भाष्यं वर्तते यत् द्वे अत्र प्रातिपदिकसंज्ञे तस्य विषयेऽपि कैयटः प्रतिपादयति गतिकारक पूर्वस्यापि इत्यत्र अपि शब्दबलात् कारक शब्दस्यापि प्रत्ययान्तस्य प्रातिपदिक संज्ञा प्रकारक शब्दस्यापि समुदायस्य एवं रीत्या तदाश्रय अर्थात् कारक शब्दस्य प्रातिपदिक संज्ञायां सत्यां गतिकारोपपदानाम् इत्यने इत्येतत् अनाश्रयणे सुपि उत्पन्ने समासे कृते अपि ग्रहणात् कारक शब्दस्यापि कृदन्तत्वं वर्तते तेन गतेः उत्तरपद प्रकृति स्वरः अत्र भवितुमर्हेत् गतिकारकोपदात् कृत इति सूत्रेण एवं रूपेण अत्र व्याख्यानम् एतस्य कैयटेन विहितमस्ति। अग्रे तावत् पुनः भाष्यकारः एतद् विषये दोषम् उपस्थापयति यहापि तर्हि सांकूटिनं व्यावक्रोशी इति द्वे अत्र प्रातिपदिक संज्ञे सांकूटिन इत्यत्रापि अत्र तद्धितान्तत्वात् प्रातिपदिक संज्ञा भवति व्याक्रोशी इत्यस्यापि तद्धितान्तत्वात् प्रातिपदिक संज्ञा भवति अवयवस्यापि समुदायस्यापि द्वे प्रातिपदिक संज्ञा अत्र वर्तेते। संकूटिन इत्यस्यापि व्यावक्रोश इत्यस्यापि व्यावक्रोशी एवं रूपेण तत्र कृदन्तत्वात् प्रातिपदिक संज्ञा अथ च समुदाय समासत्वात् प्रातिपदिक संज्ञा तत्र अवयवस्य या प्रातिपदिक संज्ञा तदाश्रया अवैधात् उत्पत्ति प्रसजेत अर्थात अवयाश्रय या प्रातिपदिक संज्ञा वर्तते तदाश्रयः अत्र स्वरादेः विधानम् अत्र भवितुमर्हेत्। एतदर्थम् अत्र तादृशः दोषः आपतति तदा उच्यते अवयवात् उत्पत्तौ सत्यां को दोषः। यदा अवयवात् उत्पत्तिर्भवति अर्थात अवयवात् यदा कार्यं जायते तदा कः दोषः इति जिज्ञासायाम् उच्यते कौम्भकारेयः न सिद्ध्यति। कथम् अवयस्य वृद्धिस्वरौ स्यात् अवयस्य स्यात् अवश्य वृद्धिस्वरः स्यात् कौम्भकारे इति न स्यात् कुंभकार इति शब्दः तत्र ठक् प्रत्यये कुंभकारेयः इति भवति। कौम्भकारे इति शब्दः वस्तुतः अत्र उपलक्षणत्वेन गृहीतः वर्तते। एवं सांकुटिनं ब्राविक्रोशी एवं भूताः प्रयोगाः सिद्धाः न भविष्यन्ति। कथं समुदायावयव सन्निधाने द्विर्वचनवत् समुदाये एव प्रकृतित्वेन आश्रयिष्यते तेन प्रकारके अत्र दोषः स्यात्। हर प्रकारः इति समुदायः वर्तते समुदायः कृदन्तत्वे तदन्तरभावात् गते तदाश्रयः स्वरः अत्र न स्यात् पूर्वदत्वाभावात् इति कथनस्य आशयः। किंच समुदाये दिरुक्ते अवयवापि दिरुक्ता भवन्ति इति पृथक् दुर्वचनं न प्रयुज्यते। इह तु समुदायात् उत्पत्तौ तस्यैव अंगसंज्ञायां तन्निबन्धनानि अत्र ये समुदायात् यदा कार्यं स्यात् तदा अंगसंज्ञा समुदायस्य स्यात्। अतएव उच्यते अत्र इह तु समुदायात् उत्पत्तौ तस्यैव अंगसंज्ञा तस्य अर्थात् समुदायस्यैव अंगसंज्ञा भविष्यति। तो समुदायसंज्ञायां जातायाम् अत्र तत्र अंगसंज्ञा निबन्धनानि यानि कार्याणि तेषां प्रवृत्ति यत्र स्यात् अवयवानाम् इत्यत्र अवयवादौ प्रत्योत्पत्ति प्रसंगः अत्र न भवति। तत्र कुंभकार शब्दे यदि कार शब्दस्य प्रातिपदिक संज्ञा कुंभकारिति समुदायस्य प्रातिपदिक संज्ञा तर्हि गतिकारको पदानाम् इत्येतत् अत्र आश्रय एतस्य आश्रयणं न स्यात्। कारक शब्दात् प्रातिपदिकान् गीप् कृते कारी शब्दस्य स्त्री प्रत्यान्तत्वात् तत एव ढकि सति तस्यैव अत्र आदिवृद्धि स्यात्। तेन कुंभकारेयः इति स्यात् कौम्भकारेयः इति प्रयोगः न सिद्ध्यति इति कथनस्य आशयः।
एवं भूतः विचारः अत्र कैयटेन अत्र विहितः वर्तते। अग्रे भूयान् विचार विस्तृभिः अत्र नोच्यते। अग्रे भाष्यं वर्तते किम् अर्थात् तस्मात् प्रयोजनम् एव अस्याः परिभाषायाः तत्र स्वरूपं वर्तते। अर्थात् गतिकारकोपपदानां अत्र यत् परिभाषा वर्तते यत् अत्र गतिकारकोपन कृद्भिः सह समासनं प्राक् उत्पत्तेः इति परिभाषायाः सांकूटिनं व्यावक्रोशि इत्यादि सिद्धये अत्र प्रयोजनम् अस्ति। अतः एषा परिभाषा करणीया। सांकूटिनम् इत्यादि अत्र उभयोः परिभाषयोः अत्र ग्रहणं भवति। गतिकारको कृद्भिः समास प्राक् उत्पत्तेः कृद्गर्जन गतिकारकोपस्यापि ग्रहणम् इति परिभाषाद्वयेन अत्र आश्रयणं करणीयं। न केवलं कृद्ग्रहण परिभाषा अत्र सिद्ध्यति एव रूपेण अत्र कैयटः प्रतिपादयति। अतएव उभाभ्यां तु खलु सिद्ध्यति इत्युक्तं वर्तते भाष्ये। तो एवं अत्र अनेन ज्ञायते यत्र सांकूटिनम् इत्यस्य व्यावक्रोशि इत्यस्य सिद्धये गतिकारकोपदानां कृद्भिः सह समासनं प्राक् उत्पत्तेः इति परिभाषापि अंगीक्रियते। अथ च कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहण इति परिभाषापि अंगीक्रियते इति अत्र समाहितं भगवता भाष्यकारेण। तस्यैव विचारः अत्र कैयटेन नागेशेनापि अत्र दत्तं वर्तते। अग्रे तावत् वार्तिकं वर्तते। अवदातायां तु गीप प्रसंगः। अवदातायां गीप प्राप्नोति। अवदाता ब्राह्मणी वर्णादनुदात्तात्वोपधात्तो न इति। अर्थात अवदाता अवपूर्वक डुदाय दाने धातो यदात्ता प्रत्यय क्रियते तदा अत्र अवदातायाम् इत्यत्र स्त्रीत्व विवक्षायां गीप प्रत्ययस्य अत्र प्राप्ति स्यात्। यतो हि अत्र केन गीप प्रत्ययः स्यात् वर्णादनुदात्तोपधातो न इति सूत्रेण अत्र गीप प्रत्ययः स्यात्। यतो हि तकारान्तः वर्तते। स्त्रीत्व विवक्षाम् अनेन टाप् प्रत्ययं प्रबाध्य अत्र ङीप् प्रत्ययस्य प्रसंगः स्यात्। यतो हि गतिकारकोपदानां प्राक् सुत्पत्तेः गतिकारकोपदानां कृद्भिः सह समासनं प्राक् सुत्पत्तेः इति रीत्या सुत्पत्तेः प्रागेव यदा समासः तदा इत्थं स्यात्। वर्णादनुदात्तोपधातो न इति सूत्रेण अत्र कार्यं सिद्ध्यति। अर्थात् अत्रापि ङीप् प्रत्ययः स्यात्। अत्र अवदात शब्दः वर्णानां तरणितान्तानाम् इति सूत्रेण आद्युदात्तः वर्तते। गतिकारेषु उत्पत्तेः पूर्व समासात् अकारान्तश्च अत्र ङीप् प्रत्ययः अच्च तकारस्थाने नकारः इति स्यात्। तेन अवदानी इति स्यात्। अवदाता इति न सिद्ध्येत्। उच्यते अत्र दोषः नास्ति। कथमिति? यतो हि वर्णवाचिनः ये शब्दाः सन्ति तकारान्तः अत्र स्त्रीत्व विवक्षायां वर्णादनुदात्तात्वो न इति सूत्रेण तत्र ङीप् कार्यं तकारस्य नकारादेशश्च भवति। किन्तु अयं यः अवदात शब्दः वर्तते सः वर्णवाची एव नास्ति। तो वर्णवाची नास्ति इति कृत्वा तत्र प्रवृत्तिर्न भवति। प्रश्नः भवति तर्हि कम् अर्थं कथयति? उच्यते विशुद्धवाची अत्र शब्दः वर्तते। अवदाता नाम विशुद्धः। यतो हि अत्र विशुद्धवाची वर्तते अतः अत्र न भवितुमर्हति। कार्यं तस्य स्वरूपं त्रीण्यस्त्रीणि यस्यावदातानि विद्यायोनिश्च कर्वच
एतच्छिवं विजानीहि ब्राह्मणस्यास्य ब्राह्मणाग्रस्य लक्षणम्। अर्थात अत्र विशुद्धत्वं वर्तते। अतः विशुद्धि त्रीणि यस्य अवदातानि लक्षणानि स्वरूपाणि यस्य तीन किं विद्या भवतु, योनिश्च भवतु, कर्म च भवतु। एतच्छिवं विजानीहि ब्राह्मणाग्र्यस्य लक्षणम्। तो अर्थ वर्णांतर व्यकीरणेपि विशुद्धम् उपादाय अस्य ग्रहणं भवति। वर्णांतर नाम गौरातिरिक्तम्। केवल गौरः भवति स एव ब्राह्मणः, यः श्यामलः भवति, कृष्णः भवति, तस्य ब्राह्मणः नास्ति, एवं तस्य उपेक्षणं न भवति। ब्राह्मणः कः? यः तत्र वेदादि विद्याम् अधीतवान्, यस्य माता अपि ब्राह्मणी भवति, पिता अपि ब्राह्मणः भवति, अतः तत्र योनि शुद्धः भवति। एवं कर्म तस्य ब्राह्मणोचितानि कर्माणि तस्य भवन्ति। स एव ब्राह्मणः कृष्णो वा भवतु, गौरो वा भवतु, श्यामो वा भवतु, तत्र हेतुर्नास्ति। अर्थात एवं रूपेण अत्र एवं तादृशस्वरूपमादायैव तत्र तस्य स्वरूपम्। अत्र अवदात शब्दः गौरवाचकः नास्ति, अपितु तस्य अतएव अत्र विशुद्धवाची स्वरूपं तस्य ब्राह्मणत्वं सिद्ध्यति। एवं सूर्याद्देवतायां चावक्तव्यः पुंयोगादाख्याम् इति विषये एव यदा सूर्यशब्दः वर्तते तत्र सूर्याद् द्विविधः वर्तते। यदा सूर्यस्य स्त्री या वर्तते सा तत्र सूर्यस्य स्त्री सूर्या इत्युच्यते। संज्ञा नाम्नी या वर्तते, संज्ञायाः तत्र सूर्यस्य इति सूर्यायाः ग्रहणं भवति, छायायाः ग्रहणं भवति। किन्तु या सूर्यात् पुत्रम् उत्पादितवती एवं भूता काचिन् मानवी वर्तते, यथा कुन्ती इति वर्तते, तो कुन्ती अत्र सूरी इति भवति, अर्थात् तत्र ङि प्रत्ययः भवति। अतः सूर्यात् देवतायाम् अत्र चाप् प्रत्ययः भवति। देवतां किमर्थम् इति सूरी इति, सूर्यस्य स्त्री सूरी इति अत्र स्यात्, अत्र सूर्या इति न भवेत्, अतः कुन्ती इत्यस्य सूरी इत्यापि संज्ञा वर्तते। एवं रूपेण पुंयोगादाख्यायम् इति सूत्रस्य व्याख्यानम् अत्र कृतं वर्तते। अग्रे तावत् सूत्रं वर्तते पुंयोगादाख्यायम्। पुंयोगादाख्यायम् इति सूत्रस्य क्षमताम् अग्रे सूत्रं वर्तते पुंयोगादाख्यस्य अनन्तरम् इन्द्र वरुण भव शर्व रुद्र मृड हिमारण्य यव यवन मातुलाचार्याणाम् आनुक। एतस्य सूत्रस्य तात्पर्यं भवति इन्द्र वरुण भव शर्व रुद्र मृड हिम अरण्य यव यवन मातुल आचार्य। एते ये प्रातिपदिकसंज्ञकाः शब्दाः सन्ति तेभ्यः स्त्रियां जो तत्र स्त्रियां ङीष प्रत्ययः भवति। अथ च अत्र प्रकृतेः आनुक इति आगमः भवति। यथा अत्र इन्द्राणी शब्दः भवति, इन्द्रस्य स्त्री इति विग्रहे अत्र पुंयोगादाख्यायाम् इति सूत्रे अत्र ङीष प्राप्तः। तत्सूत्रं प्रवाद्य इन्द्र वरुण इति सूत्रेण अत्र ङीष प्रत्ययः भवति, प्रकृतेः आनुक आगमः भवति। आनुक इति कित् वर्तते, अतः प्रकृतेः अनन्तरम् आन इत्युपस्थिते ककारस्य संज्ञा भवति। तेन इन्द्र आन इ इति भवति। अत्र दीर्घे इन्द्रान इ सम्मेलने सति इंद्राणि नकारस्य णत्वे इंद्राणि इति भवति। एवमेव येषाम् अत्र पुंयोगः एव विष्यते तेषाम् आनुक आगम मात्रं विधीयते। प्रत्ययस्तु पूर्वेण सिद्धः। किं तात्पर्यं? येषाम् अत्र पुंयोगे एव इष्यते, अर्थात पुंयोगे एव यथा इंद्रस्य पत्नी, वरुणस्य पत्नी, भवस्य पत्नी, शर्वस्य पत्नी, रुद्रस्य पत्नी, मृडस्य पत्नी, अत्र एतेषु विषये किमस्ति?
यत् पुंयोगे एव अत्र गीष विधानं भवति, अतः अत्र पुंयोगे एव गीष विधानस्य सत्त्वात् पुंयोगादाख्यं सूत्रेण अत्र गीष प्रत्ययः भवति, तर्हि एतत् सूत्रं किं करोति? आनुगागम मात्रं तत् विधीयते अनेन। अतएव अत्र भाष्यकारः भवति येषामत्र पुंयोगे विषये तेषाम् आनुक आगम मात्रं विधीयते, प्रत्ययस्तु पूर्वेणैव सिद्धः, अर्थात् पुंयोगादाख्यम् इति सूत्रेण सिद्धः। किन्तु ये अन्ये शब्दाः सन्ति, यथा अत्र हिम शब्दः, अरण्य शब्दः, यव शब्दः, यवन शब्दः, मातुल शब्दः, आचार्य शब्दः, तत्र कार्यद्वयं विधीयते अनेन सूत्रेण, गीष् प्रत्ययोपि विधीयते अथ च अत्र आनुक आगमोपि विधीयते। अतएव अत्र अनेषां तु उभयं विधीयते, इंद्राणि वरुणानि भवानि सर्वाणि रुद्राणि मृडानि, अत्र केवलम् आनुगागमः अनेन सूत्रेण, गीष् प्रत्ययस्तु पुंयोगादाख्यम् इति सूत्रेण। किन्तु हिम शब्दात् हिरण्य शब्दात् हिमारण्योर्महत्ते, महति हिमा हिमानि, महत् अरण्यम् अरण्यानि, एवं रूपेण अत्र महद्धिमं हिमानि, महत् अरण्यम् अरण्यानि, अत्र हिम शब्दात् महत्वार्थे अत्र अनेन सूत्रेण अत्र गीष् प्रत्ययः भवति, आनुगागमः भवति, हिमानि इत्येतत् एव अरण्य शब्दादपि महत् अरण्यम् इति महत् अर्थे अत्रापि अरण्य शब्दात् प्रकृतसूत्रेण अत्र गीष् प्रत्ययः आनुगागमश्च भवति, तेन अरण्यानि भवति। एवं दोषे अर्थे दुष्टः यवः यवानि इति यव शब्दात् तत्र भवति, तेन यवानि इति भवति। एवं लिपि अर्थे यवनस्य लिपिः इति यवनानि लिपिः, अर्थात् यवन शब्दात् अत्र गीष् प्रत्ययः अथ च आनुगागमः कृते सति यवनानि इति भवति। उपाध्याय मातुलाभ्यां वा, अत्र उपाध्याय शब्दः एवं मातृ शब्दः, अत्रापि आनुगागमः अथ च तत्र गीष् प्रत्ययः भवति। उपाध्यायस्य स्त्री उपाध्यायिनी, उपाध्यायी, मातुलस्य स्त्री मातुलानि मातुली, एवं रूपेण अत्र गीष् प्रत्ययः भवति। पूर्वसूत्रेण आनुगागमः अत्र विकल्पेन भवति, तेन उपाध्यायिनी उपाध्यायी मातुलानि मातुली इति रूपत्वम् अत्र सिद्ध्यति। उपाध्याय मातुलः योगीष् तत्संयोगेन अत्र आनुगागमः विकल्पेन भवति इति, तेन उपाध्यायस्य अप्राप्तः मातुलस्य तु नित्यं प्राप्तः अत्र आनुविकल्प्यते, अर्थात् अत्र प्राप्त विभाषा वर्तते। आचार्यादणत्वं च, आचार्य शब्दात् अत्र अनुगागमः गीष् प्रत्ययः अथ च णत्वाभावः इति कार्यत्रयम् अत्र विधीयते। तेन आचार्यस्य स्त्री आचार्यानि आचार्या इति रूपद्वयम् अस्यास्य, अर्थात् वैकल्पिकविधानम् अत्र भवति। अर्य क्षत्रियाभ्यां वा, एवं अर्य शब्दात् क्षत्रिय शब्दादपि विकल्पेन अत्र अनुगागमः गीष् प्रत्ययश्च भवति। तेन यदा अत्र गीष् प्रत्ययः आनु इति कार्यद्वयं विधीयते तदा अर्याणि इति, यदा न भूत् तदा अजन्तत्वात् तत्र टापि सति अर्या इति भवति। एवं क्षत्रियाणि क्षत्रिया, विना पुंयोगेन स्वार्थे एव अयं विधिः। यदा पुंयोगः न भवति तर्हि अनेन सूत्रेण स्वार्थे एव तत्कार्यं जायते। पुंयोगे तु गीषैव भवितव्यं, तेन अर्यी क्षत्रियी इति रूपद्वयं सिद्ध्यति। मुद्गलात् छन्दसि लिच्च, रथीरभून् मुद्गलानि गविष्टौ इति उदाहरणमत्र जायते। अत्र मुद्गल शब्दात् अत्र किं भवति, अत्र गीष् प्रत्ययः अनन्तरं तत्र आनुगागमः अथवा लिच्च अर्थात् लित्वं भवति, लित् स्वरः अत्र जायते। एवमर्थम् अत्र अयं विचारः एवं भूतः अत्र संजातः काशिका ग्रन्थे इंद्र वरुण भव शर्व रुद्र मृड हिमारण्य यवनाना मातुलाचार्याणां मानुकिति सूत्र विषय। अधुना वयं विचारयामः कीदृशः विचारः भाष्यग्रन्थे वर्तते। प्रायः भाष्यग्रन्थे यः विचारः भवति तस्य सूक्ष्म विचारः काशिका ग्रन्थेऽपि क्रियते, तथापि
भाष्यस्य चिन्तनम् अपूर्वं भवति इति कृत्वा भाष्यग्रन्थोऽपि विचार्यते। तत्र अधिकं तस्य सूत्रस्य विचारम् अकृत्वैव अत्र केवलं यानि प्रमुखानि वार्तिकानि सन्ति तान्येव उदाहरति भाष्यकारः। हिमारण्ययोर्महत्त्वे अर्थात हिम शब्दात् अरण्य शब्दात् महत्त्वार्थे अत्र महत् हिमं हिमानि महत् अरण्यम् अरण्यानि इति रूपेण अत्र गीष विधानार्थम् आनुग विधानार्थम् अत्र स्वरूपं वर्तते। अर्थात अत्र कार्यद्वयमेव अनेनैव सूत्रेण भवति महत्त्वार्थे भवति इति अत्र एतद् वार्तिकं सूचयति। एवं दोषार्थे यव शब्दात् भवति यवाद् दोषे इति वार्तिकं। यवाद् दोषे इति वक्तव्यं दुष्टः यवः यवानि जात्यन्तरम् एव अभिधीयते। दोषस्तु यवत्व जाते रभावे तदाकार अनुकृति मात्रम अत्र वर्तते। अत्र दुष्ट माने यवस्य स्वरूपं तु गृह्यते किन्तु अयम् अन्य विशेषः यवः नास्ति एवं रूपेण तत्र तदर्थम् अत्र दोष वर्तते। दुष्ट यवः यवानि इति जायते। एवं यवनाल्लिप्याम् इति वक्तव्यम्। यवनानि लिपिः अत्र यवनस्य इयम् इति विग्रहे अत्र अण् प्रत्ययः भवति। अण् प्रत्ययः प्राप्तः तस्य बाधकः तृङीष प्रत्ययः भवति। अत्रापि तत्र आनुक आगमः गीष प्रत्ययः कृते सति यवनानि इति रूपं सिद्ध्यति। एवं उपाध्याय मातुलाभ्यां वा इति वार्तिकं वर्तते। अत्र उपाध्याय शब्दः सूत्रे नोक्तः, मातुल शब्दस्तुक्तः वर्तते। अतः अत्र प्रयोगद्वयम् आदाय अत्र वार्तिककारेण अत्र विकल्पेन अत्र आनुकागमः ङीष् प्रत्ययस्य विहितः। तेन उपाध्यायी उपाध्यायिनी मातुली मातुलानि इति रूपद्वयं सिद्ध्यतः। अत्र ङीष् प्रत्ययः पुंयोगात् इत्येव नित्यः। अत्र भाष्ये अतएव उपाध्यायी उदाहरणात् ज्ञायते। इंगश्च इति सूत्रे स्वयं अध्यापिका तस्याम् उपाध्यायी उपाध्याया इति पुल्लिंग विषये अत्र उक्तं वर्तते। मुद्गलात् छन्दसि लिच्च मुद्गलात् छन्दसि लिच्च इति वक्तव्यम्। रथीतरमुद्गलानि रथीरभून्मुद्गलानि अत्र ङीषः लित्वात् अत्र आनुगाकारस्य लित् स्वरः आनुकः यः आकारः वर्तते तस्य लित् स्वरः भवति इति कथनस्य आशयः। अग्रे तत्र वार्तिकं भवति आचार्यात् अणत्वं च अर्थात् आचार्यादपि आनुगागमः ङीष प्रत्ययः भवति किन्तु तत्र यः आनुक घटकः नकारः तस्य णत्वं न भवति, अणत्वं तत्र विधीयते। तेन आचार्याणि इति भवति, आचार्याणि इति न भवति। अर्य क्षत्रियाभ्यां वा अर्य शब्दात् क्षत्रिय शब्दादपि तत्र विकल्पेन आनुगागमः ङीष प्रत्ययः भवति। तेन ङीष भावे तत्संयोग आनुग भावे अत्र अर्या इति रूपं टापि सति भवति। पक्षे अर्याणि इति एवं क्षत्रिय क्षत्रियाणि इति एवं रूपेण एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण एवं रीत्या कृतं वर्तते। अग्रे तावत् सूत्रं वर्तते क्रीतात् करणपूर्वात्। क्रीतात् करणपूर्वात् इति सूत्रविषये अत्र काशिकाकारः कथयति करणं पूर्वम् अस्मिन् इति करणपूर्वं प्रातिपदिकम्। अर्थात् करणकारकं यस्य पूर्वपदत्वेन वर्तते पूर्वं वर्तते मुहुता यः क्रीत शब्दः वर्तते। एवं क्रीत शब्दान्तात् प्रातिपदिकात् करणपूर्वात् स्त्रियां ङीष प्रत्ययः भवति। यथा वस्त्रेण क्रियते वसनेन क्रियते इत्यादि विग्रहाः एते सन्ति। अत्र वस्त्रेण सह अत्र क्रीत शब्दस्य समासः, वसन शब्दस्यापि क्रीत इति शब्देन समासः भवति। समासे सति अत्र क्रीतात् करणपूर्वात् अत्र करणपूर्वः अत्र क्रीत शब्दः वर्तते। वस्त्रक्रीत इत्यत्र वसनक्रीत इत्यत्र अत्र क्रीत शब्दान्तं प्रातिपदिकं करणपूर्वं वर्तते। अत्र वस्त्रक्रीत एवमेव तत्र वसनक्रीत। अनेन सूत्रेण अत्र किं भवति ङीष प्रत्ययः भवति, नित्यः ङीष प्रत्ययः। तेन वस्त्रक्रीति वसनक्रीति इति रूपद्वयं सिद्ध्यतः प्रसिद्ध्यति। करणपूर्वात् इति कृतं सुक्रीति। अत्र सुक्रीति सुक्रीता दुष्कृता सुष्ठु
क्रीता अत्र दुःखेन क्रीता तत्र करणपूर्वं नाति अत्र सुष्ठुक्रीता दुष्टुक्रीता एवं रूपेण तत्र स्वरूपमस्ति। फलतः अत्र करणपूर्वत्वाभावात् तत्र ङीष् प्रत्ययः न भवति। स्त्रीत्वविवक्षायां टापि सति सुक्रीता दुष्क्रीता इति भवति। इह कस्मान्न भवति? सा हि तस्य धनक्रीता प्राणेभ्योऽपि गरीयसी। अत्र धनक्रीता तत्रापि कथं न भवति धनक्रीता इत्यत्र तत्रापि ङीष् प्रत्ययः हेतुः यत्र तृतीयान्तं धनेन क्रीता धनक्रीता वर्तते तर्हि अत्र तु भवितव्यम्। उच्यते अत्र डावन्तेन समासः। अत्र क्रीत शब्दः यः वर्तते सः डाप् प्रत्ययान्तः वर्तते। अनन्तरं तत्र धनेन क्रीता धनक्रीता एवं रूपेण तत्र समासः सञ्जातः। अतः अत्र तादृशं स्वरूपं न भवति। गतिकारको बदाम कृत समासं प्राक् उत्पत्ते इत्यत्र बहुलं तदुच्यते कर्तिकरणे कृता बहुलम् इति बाहुलकात् अत्र तादृशस्य स्वरूपस्य ग्रहणं भवति। एवं रूपेण एतस्य विषये व्याख्यानम् अत्र काशिकाकारेण विहितं। भाष्यकारः अत्र किं वदति विचारयामस्तावत्। भाष्यकारः कथयति अत्र विषये यत् करणपूर्वादिति किमर्थम्। करणपूर्वात् इति कथमुक्तं केवलं क्रीतान्तात् प्रातिपदिकात् इत्येव सूत्रं स्यात्। करणपूर्वात् क्रीतान्तात् प्रातिपदिकात् स्त्रीत्वे द्वैते अत्र ङीष् प्रत्ययः भवति इति कथं वर्तते? गवा क्रीता अश्वेन क्रीता अत्र करणपूर्वत्वम् अस्ति किन्तु अत्र गवा क्रीता गोक्रीता अश्वेन क्रीता किन्तु अत्र करणपूर्वात् माने अत्र प्राप्नोति। करणपूर्वात् इति कथनेपि गवा क्रीता अश्वेन क्रीता अत्रापि ङीष् प्राप्नोति। एषोऽपि क्रीतशब्दः करणपूर्वः। क्रियमाणे करणपूर्वग्रहणे पूर्वशब्दस्य व्यवस्था वाचित्वात् अनिष्टप्रसङ्गः इति अत्र कथं न भवति कर्मप्रत्यये। अनया रीत्या अत्र प्रश्नः भवति गवा क्रीता अश्वेन क्रीता अत्र कथं न भवति ङीष् प्रत्ययः इति शङ्का अत्र जायते। उच्यते विभक्त्या व्यवहितत्वात् न भविष्यति। कर्मादीनां द्योतिका विभक्तयः इति दर्शने इदमुच्यते। अन्यथा विभक्ते करणाविधाने व्यवधानाभावः। अत्र विभक्ते करणाविधाने अत्र व्यवधानाभावः किन्तु अत्र कर्मादीनां द्योतिकाः अत्र विभक्तयः वर्तन्ते तेषां तत्र सत्वात् अत्र व्यवधानस्य करणस्य व्यवधानस्य अत्र सत्वात् अत्र ङीष् प्रत्ययः न भवति। समासः तत्र स्यात् तर्हि भवितुमर्हति। तात्पर्यमित्थमस्ति। यदि तर्हि विभक्तिरपि व्यवधायिका भविष्यति मनसा क्रीति अत्र न सिद्ध्यति। अत्रापि करणपूर्वत्वं वर्तते मनसा क्रीता इत्येव स्यात् तत्रापि विभक्ति व्यवधायिका वर्तते। तदा उच्यते अत्र तथा नास्ति यतोहि अत्र तृतीयायाः अलुको वर्तते मनसः संज्ञायाम् इति सूत्रेण अत्र तृतीयः अलुको वर्तते। एवं तर्हि नैवं विज्ञायते करणं पूर्वम् अस्मात् इति करणपूर्वशब्दात् पूर्वम् अस्मात् क्रीत शब्दात् सोऽयं करणपूर्वात् तस्मात् करणपूर्वात् क्रीत शब्दात् अनुपसर्जनात् इति एव रूपेण व्याख्यानं वयम् अस्माभिः न क्रियते। यदा एवं भूतं व्याख्यानं क्रियते तदा दोषः। तर्हि किमर्थं कीदृशं व्याख्यानं क्रियते? करणम् अस्मिन् प्रातिपदिके पूर्वं तत् इदं करणपूर्वम्। करणं करणसंज्ञकं यत् यः शब्दः यत् पदं प्रातिपदिके पूर्वं वर्तते तत् इदं करणपूर्वं भवति। तस्मात् करणपूर्वात् प्रातिपदिकात् क्रीन्तान्तात् अनुपसर्जनात् एवं रूपेण अत्र एतस्य सूत्रस्य अर्थविचारः भवति। तदा दोषः अत्र गवाक्रीता श्वेन क्रीता अत्र करणम् अस्मिन् प्रातिपदिके पूर्वम् अत्र प्रातिपदिके पूर्वम् अत्र करणशब्दः नास्ति यतोहि प्रातिपदिकत्वमेव तस्य न भवति तस्य विभक्तिं तत्त्वात् एवं रूपेण कश्चन विचारः अत्र समागतः। अतः पूर्वशब्दः अवयववचनः समास प्रातिपदिकं चान्य पदार्थः तो समास समस्तः यः शब्दः प्रातिपदिक संज्ञा तस्य अत्र ग्रहणं भवति। अन्य पदार्थः अत्र भवति समास समस्त शब्दः भवति। समस्त प्रातिपदिक शब्दः नास्ति गवाक्रीता श्वेन क्रीते न भवति। तेन वाक्ये ङीप् न भविष्यति। अत्र वाक्ये ङीष् प्रत्ययः न भवति। समस्त शब्देपि तथैव भवति एवं रूपेण अत्र चिन्तितम्।
अग्रे तावत् सूत्रं वर्तते बहुव्रीहेश्चान्तोदात्तात् इति सूत्रमस्ति। अत्रापि काशिकाकारः एतत् सूत्रस्य विषये स्वीयं विचारं प्रस्तौति। अत्र एक इतः पूर्व यत् सूत्रं वर्तते क्तादल्पाख्यायां, क्तादल्पाख्याम् इति सूत्रं भाष्ये नैव व्याख्यातं, किन्तु तस्मात् सूत्रात् अक्तात् इत्यस्य अनुवृत्तिः बहुव्रीहेश्चान्तोदात्तात् इति सूत्रे आयाति। तेन बहुव्रीहिर्यो अन्तोदात्तः तस्मात् स्त्रियां ङीष प्रत्ययः भवति इति सूत्रार्थः एतस्य निष्पद्यते। तो स्वांग पूर्वपदः बहुव्रीहिः इह उदाहरणं वर्तते। अस्वांग पूर्वपदात् विकल्पं भवति, यथा शंख भिन्नी, उरु भिन्नी, गलकोत्कृत्ति, केशलूनी एवं एते शब्दाः वर्तन्ते। तो शंखेन भिन्ना, उरुभ्यां भिन्ना, गलकेन उत्कृति, केशेन लूना एवं रूपेण ये विग्रहाः अत्र भवन्ति, तत्र भिन्न शब्दः, कृत्त शब्दः, लून शब्दः एते सर्वेपि अत्र क्त प्रत्ययान्ताः वर्तन्ते। ततः क्त प्रत्ययान्ते यतो हि सन्ति अत्र ते निष्ठा इति पूर्वनिपातः न भवति। जेजाति खलु सुखादिभ्यः परवचनम् इति सूत्रे तेषां परत्वं जायते। शङ्खादयः हि अत्र जातिवाचकाः वर्तन्ते, अतएव अत्र जाति कुल सुखादिभ्यः इत्यनेन तेषाम् अन्तोदात्ततापि सिद्ध्यति। एवं एतेषां तत्र अर्थविचारः जायते। अत्र कर्तृकरणे बहुलम् इत्यनेन अत्र समासः भवति। अत्र कुत्र पादपतितात्, अत्र तु बहुव्रीहि समासः अन्यत्र शंखभिन्नी, उरुभिन्नी, गलकोत्कृत्ति, केशलूनी इत्यत्र बहुव्रीहि समासः वर्तते। अत्र जातिकुल सुखादिभ्यः परवचनम् इत्यवचनात् अत्र तेषां निष्ठावाचकानां भिन्न कृत लून शब्दानां पूर्वनिपातः न भवति, अपितु परनिपातः भवति। शङ्खादयः जातिवाचकः शब्दः जातिकाल सुखादिभ्यः इत्यन्तोदात्तत्वं तस्य भवति। एवं रूपेण एतस्य चिन्तनं काशिका ग्रन्थे जातम्। अग्रे तत्र काशिकाकारः कथयति एकं पृथक् वार्तिकमेव प्रस्तौति। तद्वार्तिकमस्ति अन्तोदात्तात् जात प्रतिषेधः। अन्तोदात्तात् जात शब्दस्य अत्र प्रतिषेधः करणीयः, तेन दन्तजात स्तनजात इत्यत्र स्वकार्यं न भवति। एवं तत्र ङीष प्रत्ययोपि न भवति। पाणिगृहीत्यादीनाम् अर्थविशेषे, पाणिगृहीत्यादि अर्थविशेषे एव तत्र ङीष प्रत्ययः भवति, सर्वत्र न भवति। तेन पाणिगृहीति भार्या यस्यास्तु कथञ्चित् पाणिगृह्यते सा पाणिगृहीता भवति। या तो विवाहादौ पाणिनः पाणिभ्यः तत्र पाणिनेः ग्रहणं भवति, तत्र पाणेः ग्रहणं भवति, तदा पाणिगृहीति इति भवति। यस्यास्तु कथञ्चित् पाणिर्गृह्यते सा पाणिगृहीता भवति, पाणिगृहीति न भवति। एवं अबहुनय सुकाल सुखादि पूर्वादि इति वक्तव्यम् बहुकृता, अत्रापि अत्र नकारः न भवति, तेन नय इति। तो एवं अत्र कार्यं भवति। अग्रे तावत् वार्तिकं भवति अबहुनय सुकाल सुखादि पूर्वादि इति वक्तव्यम्। अर्थात् नय पूर्वक, बहुपूर्वक एवं तत्र सुखपूर्वक, कालपूर्वक एते शब्दाः सन्ति। तत्र किं भवति, अत्र ङीप् प्रत्ययः न भवति। तेन बहुकृता, अकृता, सुकृता, मासजाता, संवत्सरजाता, सुखजातः, दुःखजातः एव अत्र न भवति। जातिकुल सुखादिभ्यः अनाच्छादन इत्येवमादिना बहुव्रीहेः अत्र अन्तोदात्तता जायते। तो एवं एतत् सूत्रस्य व्याख्यानम् अत्र काशिकाकारेण विहितं वर्तते। भाष्यकारः अत्र किं चिन्तयति तावत् वयं विचारयामः। भाष्यकारस्य प्रथमम् एव वार्तिकं वर्तते अन्तोदात्ते जात प्रतिषेधः।
अंतोदात्ते जातस्य प्रति अर्थात दंत जात शब्दः यस्य अन्ते वर्तते उत्तरपदत्वेन वर्तते भूतः यः शब्दः वर्तते तत्र प्रतिषेधः भवति अर्थात अत्र तत् अंतोदात्तता न जायते तेन दंत जातः स्तन जातः इत्यत्र अंतोदात्तता न भवति अत्र वा जाति इत्यनेन अंतोदात्तं विकल्पेन भवति एकदा भवति एकदा न भवति एवं पाणिगृहीत्यादीनां विशेषे पाणिगृहीत्यादीनां विशेष इति वक्तव्यं पाणिगृहीति भार्या चेत् यस्या हि यथा कथंचित् पाणिगृह्यते तत्र पाणिगृहीता इत्येव भवति अर्थात सामान्येन कस्याचित् चेत् पाणेर्ग्रहणं भवति तथा सा स्त्री पाणिगृहीता भवति पाणिगृहीती न भवति किन्तु या भार्या वर्तते यस्य सम्यक्तया विवाहः या विहितः वर्तते सा तत्र पाणिगृहीति इति शब्देन ते पाणिगृहीति भार्यायाम् इत्युक्तं वर्तते अर्थात यस्य अग्नि साक्षि पूर्वकम यस्य पाणिग्रहणं भवति सा पाणिगृहीति भवति यस्य सामान्येन स्वीकरणं भवति सा पाणिगृहीता भवति इत्यर्थः इति भेदः वर्तते अनयोः बहुलं तणि इति वक्तव्यं किमिदं तणीति तणीति इत्यस्य किं तात्पर्यं यदि संज्ञा छन्दसोर्ग्रहणं संज्ञा विषये छन्दसः विषये यदा ग्रहणं भवति तदा तणीति इति वक्तव्यं संज्ञासोर्ग्रहणं किं प्रयोजनं भवति उच्यते प्रबद्ध विल्वन्यात्यर्थं प्रविद्ध विलुनी प्रविद्ध विलुना इति सिद्ध्यर्थः अत्र विकल्पेन अत्र ङीष्प्रत्ययः तत्र प्रवृद्ध विलुनी इति भवति यदा न भवति तर्हि टाप्स्यति प्रवृद्ध विलुना भवति प्रवृद्धं विलूनं यस्याम् इति विग्रहः अपरे तु अत्र कर्मधारें कुर्वन्ति अंतोदात्तादबहु नय सुख काल सुखादि पूर्वात् यह शब्दः अंतोदात्तः वर्तते किन्तु तस्य अग्रे बहु शब्दः वर्तते नय शब्दः वर्तते सुकाल शब्दः वर्तते सुखादयः शब्दाः वर्तन्ते तत्र एतेषु पूर्वेषु सत्सु अनेन किं भवति अंतोदात्तात् इत्यनेन कार्यं जायते तेन बहुकृता अकृता सुकृता मास जाता संवत्सर जाता सुख जाता दुख जाता क्षिप्र जाता एते प्रयोगात्र दर्शिताः एवं एतेषाम् अत्र बहूनि कृतानि अनया इति बहुकृता न कृतानि बहूनि यया स अकृता सुष्ठिकृतानि यया स सुकृता एवं रूपेण अत्र मासेन जातानि इति मास जाता तो एवं अत्र एते प्रयोगः अत्र साधिताः वर्तन्ते बहूनि कृतानि अनया इति अत्र बहुव्रीहिसमासः बहोर्नय वदुत्तर पद भूम्नि इत्यनेन अत्र अंतोदात्तता भवति एतेषु प्रयोगेषु बहुकृता अकृता सुकृता मास जाता संवत्सर जाता सुख जाता दुख जाता क्षिप्र जाता इत्यादिषु तेन अत्र बहुर्नैवदुत्तर पद भूम्नि इत्यत्र अकृता सुकृता अत्र नय सुभ्याम् इत्यनेन भवति मास जाता इत्यत्र जातिकल सुखादिभ्यः इति भवति सुखादयः अत्र सुखादिभ्यः कर्तृवेदनायाम् इति विशेषे तत्र शोभनम् एवं रीत्या अग्रे तावत् विचारः भवति जातिपूर्वात् अर्थात् अथवा जातिपूर्वादि जातिवाचकः शब्दः यदा पूर्वे भवति तदापि तत्र वैकल्पिकी प्रवृत्ति एतत् सूत्रस्य भवति बहुव्रीहौ अंतोदात्तोत्तर निमित्तेषु अन्येषु निषिद्धेषु जातिः एव अंतोदात्त निमित्तं तान्तस्य अवशिष्यते अन्यत् किमपि न अवशिष्यते रूपेण व्याख्यानं जायते तो इत्थम एतत् सूत्रस्य विचारः सञ्जातः अधुना अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।